हिरण्मयी लक्ष्मीं जातवेदो ममावह। ॐ दाङ्गमं मावहं जातवेदं लक्ष्मीमनुगामिनीं यस्या हिरण्यबिन्देहं गामसपुरुगानहम्। अस्सो पूर्वारथो मध्याहस्तिनादौ प्रबोधिनीं श्रियं देवीमुपहूये श्रीमा देवी सदा। ॐ गान्स्वस्मिता हिरण्यं प्रकारमार्द्राजलन्दुर्पातरवयन्ते पद्मस्थितं पद्मपर्णं त्वामियं पोहिष्यम्। ॐ चन्द्रां प्रभासा दशसा जलन्ते श्रियं लोके जगदिष्ठामुदारं तां पद्मनेमि शरणमहं प्रपद्ये अलक्ष्मीन्यसन्तान्ता वृणे। ॐ आदित्यवर्णं तपसोऽधिजातौ वनस्पतिस्तव वृक्षस्तविल्लं तस्या फलानि तपसा दन्तो मायातराया समायम् अलक्ष्मी। उभे मां देवं सखा कीर्तिस्तमणिना सह प्रादुर्भुतेश्वरात्मेत्यं कीर्तिबुद्धिं ददातु मे। यद्विपासामलाजिष्ठामलक्ष्मीनाशयाम्यहम् अद्भृजीं रसबुदीजं सर्वान्निन्नं दमे गृहात्। ॐ गन्धद्वारधरादष्टां नित्यं पृष्ठं करीषुणीं ईश्वरी सर्वभूतानां स्वामी अम्बोयेश्रम्। मनसो काममां कृतिं वाच शतमसो मयि पशुना रूपमन्यस्सो मयि शेष्यता तथा। कर्दमीनं प्रजाभूतारमयि सम्भव कर्दमं श्रियं वासय मे कूले मातरं पद्ममालिनी। आवसन्तु चिकृतं वसमे गृहे नीचं दिवि च मातरं श्रियं वासय मे कुले। आर्द्रा पुष्करिणीं पृष्ठे पिङ्गलापदमालिनीं चन्द्राहिरण्मयी लक्ष्मीं जातवेदममावह। आर्द्राजकर्णीं जस्ति सौवर्णाह्यमालिनीं सूर्याहिरण्मयी लक्ष्मीं जातवेदममावह। ताङ्गममावहं जातवेदं लक्ष्मीमनुगामिनीं यस्या हिरण्यबिन्देहं गामसपुरुषाणां। महादेवी च विद्महे विष्णुपत्न्यात् दिवये तन्न लक्ष्मी प्रचोदयात्। यशोजी ब्रहो भृत्यां जुहादादमन्नमं शुक्तपञ्चसाधुत्वां श्रीकामसततो जपे।